ओ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवा वहै तेजस्विनावधीतमस्तु मा विद्विषावहै शान्तिशान्तिशान्तिः अग्रिमश्लोकः अपि वायोः एव नामानि समानश्च उदानव्यानौ च वायवः हृदि प्राणो गुदेपानः समानो नाभिमण्डले उदानः कण्ठदेशस्थः व्यानः सर्वशरीरगः अत्र किञ्चित् भेदः वर्तते उदानः कण्ठदेशे स्यात् इत्यस्ति यत् मया आ, अभ्यस्तं तत् तत्र तु कण्ठदेशस्थः इति चिन्ता नास्ति तत्र द्वयमपि सम्यक् एव अत्र सन् पदच्छेदः तदनन्तरं सन्धिः वक्तुं शक्यते अपानः समानः च उदान व्यानौ उदान चयव हृदय प्राण गुद्व तत्र, गुदे प्रायः टंकण दोष अब गुदे पान एवं भवती। ओ,

सैद्यान सर्व शरीर, शरीर न सर, सर्वरीरग सर्व तो अत्र प्राणो अत्र अस्ति प्रथम विसर्ग उकारादे से उकारादेशन पूर्वसंधि सन च अत्र अस्ति चुट्वसन्धि च उदान अत्र अस्ति ग गुणसन्धि च वायवः प्राणः ओके प्राणः गुदान् अत्र अस्ति विसर्गस्य उकार अनन्तरं पूर्वरूप

उदान उदान कंठ देशे अत्र अस्थि जीवामूल्य विसर्गस्य से जीवामूल्य सैत शा, शा, उद्यान अत्र अस्थि जस्व संधि सैत व्यान सैद व्यान hmm. जस्व संधि अभवत hmm. महोदय अस्त इदानीं तत्र प्राणः प्राणः इति पुल्लिङ्गशब्दः प्रसरणेन अपसरणेन समन्तात् ऊर्ध्वेन व्याप्ता च अनिति अन् इति अनेन तत्र हलश्च इति सूत्रमस्ति सूत्रं किं वदति हलन्तात् धातोः करणाधिकरणयोः करना घञ् इति प्रत्ययः भवति तत्र रमन्ते योगिनः अस्मिन् इति रामः अपमृज्यते अनेन व्याध्यादिः इति अपामार्गः एतादृशरीत्या आगच्छति प्राणिति जीवति बहुकालम् इति तत्र प्रकर्षेण बहिः आनयति इति प्राणः णि प्रापणेति धातुः उभ्वादिगणीयः उभयपदी अस्ति तत्र ब्रह्मा इति त्रिकाण्डशेषग्रन्थः वदति अनप्राणने इति अदादिगणीयधातुः परस्मैपदी तदनन्तरं नन्दिग्रहि पचादिभ्यः ल्युणिन्यचः तत्र नन्द्यादेः ल्युः ग्रह ग्रह्यादेहिणिनिः पचादेः अच् इति अर्थः तस्य अग्रे अपानः इत्यस्ति तत्र अपानः इत्युक्ते पुल्लिङ्गशब्दः अथवा अपानम् इति वदामः चेत् तत्र नपुंसकलिङ्गशब्दः भवति अपानिति अधो निस्सरति अथवा अपनयति मलादि निस्सारयति हुँ? Uh, that uh, vayu which helps in uh, excretion. Ebo Adhaha Nayati Apanaha Tatrapini prapane etatu eba Tatra purisha Nirgama Margaha Apanaha Dehajaha vayu Apanam Brishane Gude Iti Vejenti Grantha Vadati. अग्रे समानः तत्रापि समानः इति पुल्लिङ्गशब्दमपि अस्ति समानम् इति इत्यपि रूपं भवति समन्तात् अनिति अनेन इति अथवा समानीति सम्यक् प्रकारेण प्राणिति सहमानेन वर्तते समानं मानम् अस्य इति अपि वक्तुं शक्यते सर्वत्र आनयति इति समानः शरीरस्थवायुविशेषः तत्र पिणि प्रापणे धातुः हलश्च सूत्रेण घञ् प्रत्ययः तदनन्तरम् उदानः तत्र उदानवायुः उत् ऊर् ऊर्ध्वेन आनित् अनेन उदूर्ध्वम् आनयति तत्रापि इणीप्रापणे सर्वत्र इणीप्रापणे एव भवति सो so, इट् हेल्प्स् uh, इन् द मूमेण्ट् uh, आफ् uh, वायु इन् uh, डिफ़रेण्ट् रीजन्स् इति hmm? कण्ठस्थवायुः उदानः पादयोः आस्ते हस्तयोः अङ्गसन्धिषु कर्मस्य देहोन्नयनोत्क्रमणादि कीर्तितः इति संगीत रत्नाकर ग्रंथे अस्ति एव संगीत रत्नाकर इज अ टेक्स्ट रिटन बाय शारंगदेव ही टॉक्स अबाउट नॉट ओनली अबाउट संगीतम ही टॉक्स अबाउट हाउ दिस बर्थ हैपन्स एंड हाउ फ्रॉम द वूम The baby is born. Everything he has uh, very beautifully described in Sangeeta Ratnakara, uh, Sharangadeva. There he says, uh, he talks about the, the different Vayus and all those things and um, how voice is affected um, um, with the uh, uh, Vayu also. That also he talks about. सहिसे सुदानः पादयोः आस्ते हस्तयोः अङ्गसन्धिषु कर्मस्य देहोन्नयनोत्क्रमणादि प्रकीर्तितः इति तत्र पुनः हलश्च घञ् भवति अग्रे व्यानः व्यानः इत्युक्ते व्यानिति सर्वशरीरं व्याप्नोति वि नयति इति व्यानः तत्रापि णि तत्र वि उपसर्गपूर्वक आङ् उपसर्गपूर्वक अनप्राणने इति धातुः आगच्छति तत्रापि नन्दिग्रहिपचादिभ्यः ल्युणिन्यचः सूत्रमस्ति तत्र विविधेषु जीवात्मानं प्रज्ञाम् आनयति इत्यपि एकः अर्थः दीयते तत्र प्राणयति अपानयति समानयति उदानयति व्यानयति इति वा यथाक्रमं वक्तव्यः एते पञ्च क्रमेण हृत् गुद नाभि कण्ठ सर्वदेहस्थवायुनामानि तत्र हृदि प्राणः द हार्ट् रिजन् हृदि प्राणः गुदे अपानः समानः नाभिमण्डले दट विच हेल्प इन डैजेसन दट इज सनवायु उदान कंठदेशट विच हेल्स इनर् स्पीच दट इज उदान वायु ब्यावरकु हेल्प इन दूवेंट ऑफ ब्लड एंड अदर थिंग्स इंटायर बाडी एवं अवगत वा अग्रे शरीरस्था शरी इमे रमहस्तरसी तुरयस्य दह जवो धशिघ्रं त्वरितं लघुक्षिप्रमरं द्रुतं अत्र पदच्छेदः अस्ति व पदच्छेदः संधिः हे ममौदये शरीरस्था इमे

आ, आगा, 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 ये इमे इमें रहा तरस त्र विसर्ग से सकार वरसी तो रव अथ न विसर्ग से ओकार अवग्रिन्ह त्वरितं लघु क्षिप्रम् अरं धृतं इदानीं तत्र शरीरस्था एतदेव वायोः एव विषयम् अस्ति किन्तु इदानीं वेगस्य विषयं भवति रम्हः रं सकारान्तशब्दः तत्र रम्हति सततम् इति रंह टिल् अ पर्सन् इस् अ लैफ् दीस् इस् एक्टिव् तत्र स्पीड् वेलासिटि इत्याद्यर्थेषु तस्य प्रयोग रम्हः इति प्रयोगः भवति रहिगतौ इति धातुः भवादिगणीयः तत्र रमेश्च असुन् इति उणादिसूत्रमस्ति अथवा देशे च एतदपि भवितुं शक्यते तत्र सूत्रद्वयमपि असुन् इति प्रत्ययमेव वदति तत्र रम्हः रहः इत्यादि प्रयोगाः भवन्ति रम्हति अनेन तदनन्तरम् तरस् इत्यस्ति तत्र तरस् अपि नपुंसकलिङ्गशब्दः तरति अनेन तरः तत्र त्रि प्लवनतरणयोः भुवादिगणीयधातुः परस्मैपदी तत्र अर्ष आदिभ्यः अच् इति प्रत्ययः सूत्रमस्ति तत्र अच् इति भवति तत्र तरो बले च वेगे च इति मेदिनीग्रन्थः वदति रंहश्च तरश्च रंहस्तरसी इति सान्तं पदद्वयं भवति तत्र पूर्वं रंहः आसीत् इदानीं तरस् इति अस्ति किल रंहः च तर तरः तरस्

इत्युक्ते स्पीड् इट् नौ वायुनामानि अभवत् प्रथमं तस् तत्र वायोः विषये वयं पठितवन्तः गतकक्ष्यायाम् इदानीं किमासीत् वायोः नामानि, शरीरस्था वायोः नामानि हृदिप्राणे प्राणे गुदो गुदेपानः ಪಠಿತವಂತ ಖಲ ಇಂ ತೇಗ ವೇಗ ಕಥ್ಯ ಅಹೋದ ಅರಸಿ ತಸ್ಥೆ सप्तरसी सप्तमी अस्ति सप्तमी की मर्तम होती है टिपिकली देखिए प्रथम आ रहा है हाँ तत्र रम्हा हा रम्हस तरसे तु राया हा तस्य विषय अग्रे राया हा स्यादा के लात तस्य विषय मुक्तमस अग्रे पश्यामा हम राया हा अत्र ऋणाति अनेन इति तत्र रि गतिरेषणयोः एतदपि स्पीड् इति वदामः किल तदेव तत्र केचन व्याख्याकारः किं वदन्ति एरच् इति प्रत्ययः आगच्छति इवर्णान्तात् धातोः भावे अकर्तरि संज्ञायाम् अच् प्रत्ययः भवति इति तत्र री इति धातुः अस्ति किल तस्य विषयमस्ति तत्र अकर्तरि किं भवति जयः अयः जयः क्षयः इत्याद्यर्थे ए रच् इति सूत्रम् इत्युक्ते अच् प्रत्ययः इति तत्र सूत्रानुसारम् एतद् अपि भवति भयादीनाम् उपसङ्ख्यानं भी अच् भयं वर्षम् एतादृश रीत्या पुनः अन्यदेकं अस्ति एरच् सूत्रस्य सूत्रं पश्यामः चेत् तत्र नपुंसके तादिनि वृत्त्यर्थम् इति तत्र किं भवति जव सव एतदपि तत्र वेदेषु तत्र प्रयोगः दृश्यते ऊर्वोरस्तु मे जयः पञ्चोदनसवः एतादृश इत्युक्ते तत्र जु सु इति धा धातु धातोः अप् इति प्रत्ययः आगच्छति प्रायः किन्तु एतत् सूत्रानुसारम् अत्र अच् भवति इति अग्रे तत्र रयते अनेन इति रय गतौ इति धातुः तत्र पुंसिसंज्ञायां घः प्रायेण इति सूत्रमस्ति तत्र घ इति प्रत्ययः आगच्छति इति अर्थः तस्य दन्तच्छदः इत्युक्ते लिप् वयं किं वदामः एतत् लिप् इति वदामः चेत् तत्र कवर् इति अर्थः भवति किल तादृश अर्थे दन्तस्य छदः इति अधरोष्ठौ तस्य विषये आकरः आलयः इत्यादिषु तत्र पुंसि सन्यायाम् घः इति प्रत्ययः हलश्च धातोः कर्णाधिकरणयोः घैः प्रत्ययः भवति इति लेखः वेदः वेष्टः इत्यादि रूपे हुँ? अग्रे अस्ति द लिप एंड द कॉन्टेक्स्ट देयर आई डोंट अंडरस्टैंड अत्र घः प्रायः इति उक्तम्

ರಯ ಇ ಧಾತು ಸ್ವೀಕುಮೇತ್ ಅರ್ಥ ಕ ರಯತೆ ಅನೇಕ ಅಹ್ ಪುಲಿಂಗೇ ಸ್ವೀಕು ಚೇತ್ ಘ ಪ್ರತ್ಯಯ ಆಗತಿ ತೃಶ ಅರ್ಥ ಆಗತಿ ದಂತಚ್ಛದ ಆಲಯ

स्यन्दो प्रस्रवणे इति भ्वादिगणीयधातुः आत्मनेपदी तत्र स्यदो जवे इति सूत्रमस्ति घञ् प्रत्ययः आगच्छति सूत्रेण तत्र किं भवति तत्र धातोः नकारः अस्ति किल तत् तस्य न लोपः भवति नकारस्य लोपः भवति स्यदो जवे इति तत्र जवे अभिधेये

घृतस्यन्दः ड्रिपिंग ऑफ ऑयल आर घी इत्यर्थे हं अवगतम्बा हं <laughs> अग्रे तत्र अन्यदपि सूत्रम् अस्ति जु चङ्करम्य दन्द्रम्य श्रीग्रधि

अतः तस्य एवं सौत्रधातुः इति वदन्ति इत्युक्ते सूत्रसम्बन्धि धातुः इति वक्तुं शक्यते प्रायः एतदपि तत्र टु गो टु बि क्विक् एतदर्थे एव तस्यापि प्रयोगः भवति जवनः चङ्क्रमणः दन्द्रमणः सरणः एतादृश अर्थे तस्य प्रयोगः भवति अग्रे जुगि वर्जने इति धातुः तत्र ऋदोरप् इति सूत्रमस्ति ऋकारान्तेभ्यः उवर्णान्तेभ्यः च अप् प्रत्ययः भवति इति अत्र कृ करः गृ गरः श्रृशरः स्तवः एतादृशरीत्या तत्र जवः अपि तत्र अर्ष आदिभ्यः अच् इति सूत्रमस्ति तदनन्तरम् एतानि पञ्च सवेगगतिनामानि अवगतं वा रम्हः रम्

No, no. Yeah. The, the one previous to it that Saras, even the one before that. I'm sorry. దట్ శ్లోకంకే శ్లోక దఫ్టర్ దిస్ దట్ శ్లోకం శరీరస్థాయి రంహస్తరసి తదేవ ఇదం ఉన్న కిముని

तादृश रीत्या एव तत्र कः भेदः इत्युक्ते शीघ्रादयस्तु धर्मवचना एव शीघ्रं पचति न तु जवं पचति इति वदामः किल शीघ्रं पचति ब्रह्मादयः वेगाख्यगुणपराः शीघ्रादयस्तु कालाल्पत्वपराः

So mm. come come fast, Fast. Okay. Ah. That ah. doesn't mean that doesn't mean come speedily. Come. Ah. Fast. I mean in ah. English, you know, that means both. <laughs> yes. Come quickly. One is come quick. <laughs> no, no. I'm trying to get that in my mind. Ah. Because I'm trying to so understand. It takes this time. So. <laughs> ಟಾಕ್ಸ್ ಅಬೌಟ್ ಶೀಘ್ರಾ ಕಾಳ ಅಲ್ಪತ್ವರ

घराणे भ्वादिगणीय धा शीघ्र नलदे चक्र ಕ್ಲೀಬಂ ದ್ರತಗತ ವದ್ದ ತಳದೇ ಪ್ಲಾಂಟ್ ಇಪ್ಪ ಸಿನಮನ್ ವೆರೈಟಿ ಪ್ಲಾಂಟ್ ನಳದ ಶೀಘ್ರ ಚಕ್ರಾಂಗ ಚಕ್ರ ಕ್ಲೀಬಂ ದ್ರುತಗತ तत्र द्रुतगतौ इति त्रिषु त्रिषु लिङ्गेषु भवति इति अग्रे त्वरितं त्वरते अनेन इति त्वर तत्र प्रत्ययः शीघ्रमेव तस्यापि अर्थः ञि त्वरा सम्भ्रमे इति भ्वादिगणीयधातुः सम्भ्रमः अस्ति तत्र त्व, त्वर त्वरित्य

अग्रे लघु लङ्घते अनेन इति तत्र लघुः इति स्त्रीलिङ्गे अपि भवति ओतो गुणवचनात् इति सूत्रम् उकारान्तगुणवाचकशब्दात् स्त्रीत्वं द्योतयितुं विकल्पेन प्रत्ययः विधीयते लघ्वी गुर्वी पृथ्वी इत्याद्यर्थे तत्र तत्रा लगवी चा असो सिद्धांत का उम्मीदी चा लघु सिद्धांत का उम्मीदी अगर तंबा प्रकाना लघु इत्युक्ते प्रकाना नाम औषधिः ही एक एक महोदय आ सिद्धांत का उम्मीदी ती श्रीलिंगम

व्याख्याने तु एवमेव दत्तमस्ति एनि हव् ऐल् रिफर् टु दिस् अगेन् तत्र नाम औषधी अपि औषधी नाम अपि लघु इत्यस्ति तत्र लघुः लङ्घि बं आ, आ, बं ह्योर् नलो पश्चात् उ इति उणादि सूत्रमस्ति तत्र वार्तिकमपि अस्ति लघ्वलमङ्गलीनां बालो आपद्यते इति तत्र लकारस्य रत्वमपि भवति इति एवं च रघुः इति रूपं भवति अगुरुः एतादृशरीत्या लकारस्य रकारः भवति इति एतद्वार्तिकं वदति

Uh, very you say no uh, in Tamil that it cools uh, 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 huh? uh, in uh, uh, that um, mat is made of uh, this uh, mm. uh. mm, that uh, during then, uh, summer, they put like curtain like thing mm. the they put it it is, uh, nowadays they are they using this. In water uh, also. Mm, nowadays they oh. are using this in uh, uh, this uh, scrub. Mm. Oh, Bot body scrub. scrub. Huh. Like we used to have that. Uh, uh. Another thing that uh, one more thing we used to have from plant, you know, the fibers mm. from the plant. Uh, mm. इट् huh? कूल्स् uh, द सरौण्डिङ्ग्स् hmm? uh, uh, लज्जकं लघु लयमवदाहे अष्टका पथे लघु रघुरौ मनोज्ञे निस्सारे वाच्यवत् कृष्णा कृष्णागुरुणि च पृक्का नाम औषधौ तु स्त्री इति मेदिनीग्रन्थः वदति अग्लास्रुरगदो नीरुगनातङ्को लघुः पुनः इति कल्पद्रुमः वदति पित्तप्रकोपि तीक्ष्णोष्णं रूक्षं दीपनरोचनं रसे पाके च कटुकं कफघ्नं लघु इति अष्टाङ्गहृदयः ग्रन्थः वदति दे आर् आल् रिलेटेड् टु दिस् आयुर्वेद uh, hmm? पित्तप्रकोपे uh, hmm. तीक्ष्णोष्णं रूक्षं

these thing, these things about uh, uh, being called laghu in ashtanga hridayam which mm -hmm. is a ayurveda grantha okay, or is it like uh, to reduce them we use these laghu yes. in the sense mm -hmm. of reduction okay mm -hmm. and uh, in uh, actually in uh, music also in uh, uh, laghu durtham uh, uh, to measure the time

चुरादिगणीयधातुः अस्ति दिवादिः अस्ति तुदादिः अपि अस्ति अस्माकं कृते अत्र तुदादिगणीयधातुः एव स्वीकुर्य स्वीकर्तव्यम् अत्र धातुमेव तुदादिगणीयधातुः तत्र धातु। एतत् उणादिसूत्रमस्ति स्फायि तञ्चि वञ्चि शाकि क्षिपि क्षुदि सृपि तृपि दृपि वन्द्यु वन्द् युन्दिष्विति वृत्यजिनीपति मदिमुदिखिदि एत एतद् सूत्रमस्ति तत्र तक्रं वक्रं शक्रः क्षिप्रम् इति रक् इति प्रत्ययः आगच्छति तत्र क्षिप्रं दस्रवीज्यम् इति उक्तम् अस्ति अरं ಅತ್ರ ಅರಂ ಇಪುಂಸಕಿಂಗಪದಿ ಇತಿ ಜುಹೋತ್ಯಾದಿ ಅೃಗತೈ ಇ ನಂದಿಗ್ರಹಿ ನಂದಿಗೃಹಿಪಚಾಭ್ಯ ಲ್ಯುಣಿನ್ಯಚ ಸೂತ್ರಮಸ್ತಿ ತಂದ ನಂದನ ಜನಮರ್ದಯತಿ ಜನಾರ್ದನ ಅತ್ರ ಅರಂ ಅಂಗೇ ರಥಾಂಗಸ್ಯ शीघ्र शीघ्रगयोरपि इति शाश्वतग्रन्थः वदति शाश्वतकोशः इत्युक्ते अरम् इत्युक्ते तत्र तत् दत्त तत, स्पोक्स् इति वदामः किल प्रायः तदेव द्रुतं द्रवति स्म इति द्रुगतौ इति धातुः गत्यर्थकर्मक श्लिशी स्था

एतत् त प्रयोगः भवति तत्र नृत्यविषयकशीघ्रगमनं द्रुतम् इत्युक्ते तत्र नृत्यविषयकशीघ्रगमनं नृत्ये अपि द्रुतप्रयोगः इति भवति किल सङ्गीते अपि अस्ति नृत्ये अपि अस्ति तदनन्तरं द्रवति स्म

कल्पवृक्षः इत्येव अर्थः तस्य कल्पद्रुमः अतः अत्र शीघ्रं त्वरितं लघु क्षिप्रम् अरं द्रुतम् एते कालाल्पत्व ना, नाम नामकाः रम्भः तरः रयः स्यदः जवः एते तु एतद् ದ್ರಿಯೋಗ ಪ್ರತ್ಯ ಆಗತಿ ಚೇತ್ರ ತತ್ರ ಗತಿ ವೇಗ ನಾಮ ತ್ರೂವ್ ಕೇವಲೇಗ ನುಮಃ ವಕ್ತು ಶಕ್ಯತೆ ಅಗತ್ಯ ಪೃಥಕ್ ಪ್ರತ್ಯ ಯೋಜನೆಯ ಪೃಥಕ್ ಅರ್ಥಿತಿ ತದೇ ವಾ ಡಿಫ್ರೆಂಟ್ ಪ್ರತ್ಯಯ ಗಿವ್ ದ ಡಿಫ್ರೆಂಟ್ ಮೀನಿಂಗ್ಸ್ Tadeva, uh -huh, na? Mm -hmm. Hmm? So um, We have uh, some more uh, shloka for uh, this thing, um, Vega, um, Namani, I think so. Or a um, I have to check. So, Agrima Pakshiayam Tat Sweepurma. अस्त ओम सर्वे सुखि सर्वे सन्तु निरामया सर्वे भद्रा पश्य कचिदुख् भव शातिशातिशाति